श्रीमहागणाधिपतये नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्। श्रीमहागणाधिपतये नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। ओम आञ्जनेयं महावीरं ब्रह्मविष्णुशिवात्मकं करुणार्कप्रभोशास्तं रामदूतं नमाम्यहम्। नमस्तेऽस्तु महावीर नमस्ते वायुनन्दन विलोक्य कृपया नित्यं त्राहि मां भक्तवत्सलमसाध्यसाधकस्वामिन् साध्यं तव किं वद। रामदूतकृपासिन्धो मत्कार्यं साधय प्रभो। गुरवे सद्वलोकानां विशेषे भौरीणां निधये सर्वविद्यानां दक्षिणामूर्ते नमः। प्रमेयद्वयातीतनिर्मलज्ञानमूर्तये मनोगिरां विदुराय दक्षिणामूर्ते नमः। ओम्। प्रणो देवी सरस्वती वाजभिर्वाजिनीवती धीनामवित्रिजवत्। श्रीमहासरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ यस्ते मन्यो विधद्वज्रसायकसह वोजः पुष्यति विश्वमानुषको साह्यामदा समार्यं त्वयायुजा सहस्कृतेन सहसा सहस्वता। मन्युरिन्द्रो मन्युरेवासदेवो मन्युर्होता वरुणो जातवेदाः। मन्युं विषयीलते मानुषीर्याः पाहि नो मन्यो तपसा सजोषाः। अभीहि मन्यो तपसस्तवीयान् तपसा जुजा विजहि शत्रून्। अमित्रः वृत्रः दस्युः च विश्वावशून्या भरात्पन्नः। त्वं हि मन्यो अभिभूत्योजा स्वयंभूर्भामो अभिमातिशाहः। विश्वचर्षणिः सोहुरिः सहावानस्माः सोजः पृतना सुधेहि। अभागः सन्नवपरेतो अस्मि तव क्रत्वा तविशश्च प्रचेतः। तं त्वा मन्यो अक्रतुर्जिहीळाहं स्वातनोर्बलदेयाय मेहि। अजं ते अस्युपमे ह्यर्वान् प्रतीचीनः सहुरे विश्वधायः। मन्यो वज्रन्नभिमामाववत्स्वहना पदस्योन्नृतपोऽध्यापेः। अभिप्रेहि दक्षिणतो भवामेधा वृत्राणि जङ्घना वभूरि। जुहोमि ते धरुणं मध्वो अग्रमुभावुपांशु प्रथमापि भावा। त्वया मन्यो शरधमारुजन्तो अर्षमाणासो दृशितामरुत्वः। दिग्मेशव आयुधा संशिशानाभिप्रजन्तु नरो अग्निरूपाः। अग्निरिव मन्योत्विषितः सहस्वसेनानीन्नः सहुरे हूतयेधि। हत्वा शत्रून् विभजस्व वेद ओजोमिमान् विमृधोऽनुदस्व। सहस्वमन्यो अभिमातिमस्मि नृजन् मृणन् प्रमृणन् प्रेहि शत्रून्। उग्रन्ते पाजोनन्वारुरुध्रे वशे वशन्न यशजेकजत्वम्। एको बहूनामसि मन्यवीलितो विषं विषं युधये संशिशाधि। अकृत्वरुत्वया युजा वयं द्युमन्तं घोषं विजयाय कृण्महे। विजयशकृतीन्द्रियवानवब्रूस्माकं मन्यो अधिपा भवेह। प्रियन्ते नाम सहुरे गृणीमसि विद्मातमुत्संयत बबूधा। आभूत्या सहजा वज्रसायकसह बिभर्ष विभूत उत्तरम्। कृत्वा नो मन्यो सह मेध्येधि महाधनस्य पुरुहूत संसृजे। संसृष्टं धनमुभयं समागृतमस्मभ्यं दत्तां वरुणश्च मन्युः भियं दधानाशत्
भियं दधान हृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् धन्वनागा धन्वना जिञ्जयेम धन्वना तीव्राः समदो जयेम धनुष्यत्रोरपकामन् गृह्णोति धन्वना सर्वाः प्रतिशोजयेम शान्ता पृथिवी शिवमन्तरिक्षं द्यौर्नो देव्यभयन्नो अस्तु शिवादिशः प्रदिश उद्दिशो न आपो विश्वतः परिपान्तु सर्वतः शान्तिः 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 ॐ संसृष्टं धनमुभयं समाकृतमस्मभ्यं दत्तां वरुणश्च मन्युः भियं दधान हृदयेषु शत्रवः पराजितासो अपनिलयन्तां धन्वनागा धन्वना जिञ्जयेम धन्वना तीव्राः समदो जयेम धनुष्यत्रोरपकामन् गृह्णोति धन्वना सर्वाः प्रतिशोजयेम शान्ता पृथिवी शिवमन्तरिक्षं द्यौर्नो देव्यभयन्नो अस्तु शिवादिशः प्रदिश उद्दिशो न आपो विश्वतः परिपान्तु सर्वतः शान्तिः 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 ॐ संसृष्टं धनमुभयं समाकृतमस्मभ्यं दत्तां वरुणश्च मन्युः भियं दधान हृदयेषु शत्रवः पराजितासो अपनिलयन्तां धन्वनागा धन्वना जिञ्जयेम धन्वना तीव्राः समदो जयेम धनुष्यत्रोरपकामन् गृह्णोति धन्वना सर्वाः प्रतिशोजयेम शान्ता पृथिवी शिवमन्तरिक्षं द्यौर्नो देव्यभयन्नो अस्तु शिवादिशः प्रदिश उद्दिशो न आपो विश्वतः परिपान्तु सर्वतः शान्तिः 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 ॐ श्रियमेवावरुन्धे सीते वाते पुनन्निवेत्याः क्षेमो वै राष्ट्रस्य सीतो वातः क्षेममेवावरुन्धे शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति. మోహన్వాణి తెలుగు పోడ్కాస్ట్ వింటున్న శ్రోతలందరికీ హృదయపూర్వక ధన్యవాదాలు. వినండి, వినిపించండి, వింటూనే ఉండండి. మోహన్వాణి తెలుగు పోడ్కాస్ట్ మీరు వింటున్నారు. మోహన్వాణి మా కార్యక్రమాలు మీకు నచ్చితే ఇప్పటివరకు మా ఛానల్కి సబ్స్క్రైబ్ చేసుకోకపోతే వెంటనే ఈ క్షణమే సబ్స్క్రైబ్ చేసుకుని ఆ పక్కనుండే బెల్ బటన్ని మ్రోగించి అందరికీ షేర్ చేసి మీ విలువైన కామెంట్ను కూడా చేసి మమ్మల్ని ప్రోత్సహిస్తారని కోరుతున్నాను.